देव दुष्टामुदारां त्वां पद्मिनीं शरणमां प्रपद्य लक्ष्मीर्वेण स्थितां त्वारुणीर्णो मुखे मुखे आचमनीयं समर्पयामि। आदित्यवर्णे तपसो जदातु वनस्पतिस्तवृक्षो तबिल्वः तस्य फलान्तपसानुत्तमायान्तरायाश्च वाप्या लक्ष्मीः इति पञ्चामृतस्नपयामि। उपैतमां देवसखः कीर्तिश्च मेणासः प्रादुर्भूतोऽस्मिराश्रयसं कीर्तिवृद्धिं ददातु मे। शुद्धोदकस्नापयामि क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वां निन्नतमे गृहात्। वस्त्रैकं समर्पयामि। यज्ञापवेदं परमं पवित्रं वृथापदेशाजं पुरस्तात् आयुष्यमग्रं प्रतिमञ्जुषुप्रमेज्ञापवेदं परमस्तदेदः सुवर्णदिवे यज्ञापवेदं समर्पयामि। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीमीं ईश्वरीं सर्वभूतानां तां योमक्वे श्रीगन्धं धारयामि। केयूरकङ्कणदिव्ये हरणोपरमेकलाः विभूषाण्यमोह्यानि गुरुणासुरभूषे आवरणार्थमक्षतां समर्पयामि। मल्लिकाजाचकुसुमैश्च चम्पकाफलैस्ता शतपत्रैश्च कलहारैः पूजयामि। हरिप्रिये नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। हरिद्रान् कुङ्कुमं चैव सिन्धूरगज्जलान् धूवाकिरादरुणासुरभूषे हरिद्रकुङ्कुमान् समर्पयामि। हरिद्रकुङ्कुमान् समर्पयामि। ओम हरिद्रकुङ्कुमान् समर्पयामि। मनसः काममाकुते मासः सत्यमसीमहि पशूनागं रूपमन्नस्यामहि श्रीः श्रेयतां यशः आभरणार्थम् इति पुष्पाणि समर्पयामि। मल्लिकाजाचकुसुमैश्च चम्पकावकलैस्तदा शतपत्रै सकलहारैः पूजयामि। हरिप्रियनानाविधपरिमलपत्रपुष्पाणि समर्पयामि। ॐ ऐं ह्रीं श्रीं चञ्चलाय नमः पादौ पूजयामि। चपलाय नमः गुल्भो पूजयामि। श्रीमात्रे नमः धारुणीं पूजयामि। समुद्रमदिन्ये नमः ऊरुं पूजयामि। कमलिन्ये नमः कटिं पूजयामि। सोमसूर्याग्निनयनानमनेत्रौ पूजयामि। सोऽहं नासिकाय नमः नासिकान् पूजयामि। ॐ महालक्ष्मीदेवी नमः उदरं पूजयामि। सरस्वत्यै नमः दन्तपङ्क्तिं पूजयामि। ॐ गृहलक्ष्मी नमः शिरः पूजयामि। श्रीधनमहालक्ष्मीदेव्यै नमः सर्वाण्यङ्गानि पूजयामि। ॐ श्रीधनलक्ष्मीदेव्यै नमः सर्वाण्यङ्गानि पूजयामि। संविन्मये परे देवी परामृतरसप्रिये अनुज्ञां देहि मे देवी। नवावरणार्च मे इति पुष्पाञ्जलिं दद्यात्। अतः